कृपया प्रार्थना श्लोकान् करोतु। सर्वे कृपया म्यूट् मध्ये भवन्तु। वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणे विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। धन्यवादः महोदय। अस्तु, रीटा महोदय, गृहकार्यस्य विषये कुत्र क्लेशः आगच्छति? इन् जनरल् वा इन् पर्टिक्युलर् श्लोका वा? Manmana, we have to take as a Samastapadam or Matmana. Manmana you can take Samastapadam. Samastapadam. Okay, धन्यवाद. Mahodaya, in that slokam, all the words seem simple, Parantu, to find Paryaya Padam, like for Bhakti, but I had to search and search. I found 2 Paryaya Padas, but you had to do a lot of searching, and then, and Manas, Mana, I wasn't sure. I'm still not sure. I've written something, but I'm still not sure. But Ramu Mahodaya had sent Anvaya Rachana. Right. Yeah. Is that is helpful? May I look at that afterwards, or? Go for it. I mean, before write on your own. Look at kosha.sanskrit.today. That has all the different koshas. Look at Kalpadruma. It will have the Paryaya Padas in Sanskritam or Vachaspatyam, both of them. And Shabdasagara and Apte have Angla Bhasha Paryaya Padas. So that will give a more authentic meaning to get you started. And then use that as a basis and look at Kalpadruma or Vachaspatyam to get the Samskrita Paryaya Padas. And then do it, and then refer to the material that Ramu Mahodaya sent or Medha Mishika Mahodaya's website or Gita Pravesha. Sadly, Gita Pravesha has quite a few Tankana doshas. So just be careful. And if you are unsure, ask each other or ask in the class. अस्तु। बाला महोदय आगच्छति बहुवारानन्तरं। नमस्ते महोदय। न श्रूयते, भवान् म्यूट् मध्ये अस्ति। भवतः कथम् अस्ति? अहं सम्यक् एव अस्मि। भवान् कथम् अस्ति? अहम् अपि सम्यक् अस्मि। It's been what, 6 months since we saw you? Okay, चिन्ता नास्ति। चिन्ता नास्ति, as long as you are doing well. Yes, I'm doing. अस्तु, इदानीं पर्यन्तं वयं एतावत् पर्यन्तं वयं बहु सन्धयः व्यञ्जनसन्धयः पठितवन्तः। सुधा महोदय, के व्यञ्जनसन्धयः वयं पठितवन्तः? संस्कृते प्रयत्नं करोतु कृपया। वयं जष्ट्वसन्धि, श्चुत्वसन्धि, ष्टुत्वसन्धि,
चत्वसन्धि, अनुनासिकसन्धि, अनुस्वारसन्धि, परसवर्णसन्धि, सत्यं नमुडागमसन्धि. कति सन्धयः? 8 सन्धयः। 8 सन्धयः दृष्टवन्तः। आम्। अद्य वयं नवम सन्धिं पश्यामः। गतसप्ताहे चर्त्वसन्धिं नमुडागमसन्धिं दृष्टवन्तः। नमुडागमसन्धेः नियमाः के, सुधा महोदय? यदा पदान्ते ह्रस्वस्वरात् परे न वर्णाः भवन्ति, एवं परवर्णे किमपि स्वरः भवति चेत् प्रथमपदस्य अन्तिमवर्णस्य क्रमेण आगमः भवति। तत्र सन्धिकार्यं किम्? आगमः। एतावत् पर्यन्तं वयं केवलम् आदेशः, लोपः दृष्टवन्तः। नमुडागमसन्धेः सन्धिकार्यम् आगमः अस्ति। आगमः इत्युक्ते प्रयत्नं करोतु। पूर्ववर्णस्य स्थाने अथवा परवर्णस्य स्थाने किं भवति? पूर्ववर्णस्य स्थाने न, परवर्णस्य स्थाने किमपि स्वरः भवितुं शक्यते। Then the letter repeats. पूर्ववर्ण वदतु। पूर्णवर्णः पुनरावृत्ति भवति। पूर्ववर्णस्य पुनरावृत्तिः भवति। अत्र पूर्ववर्णस्य स्थाने आगच्छति वा, नो चेत् कुत्रापि आगच्छति वा? तस्य स्थाने आगच्छति वा? It's another letter that comes in. आगमः कुत्र आगच्छति? पूर्ववर्णस्य स्थाने आगच्छति वा? पूर्णवर्णस्य परवर्णस्य मध्ये आगच्छति। उत्तमम्। उत्तमम्। अद्य वयं छत्वसन्धिः इति नूतनसन्धिं पश्यामः। छत्वसन्धिः, यथा सुधा महोदयया उक्तं, वयं जष्ट्वसन्धिः, श्चुत्वसन्धिः, ष्टुत्वसन्धिः, अनुनासिकसन्धिः, परसवर्णसन्धिः, चर्त्वसन्धिः, नमुडागमसन्धिः, अनुस्वारसन्धिः च दृष्टवन्तः। अद्य नूतनसन्धिः एकः अस्ति, छत्वसन्धिः नाम्ना। तं वयं अद्य पठिष्यामः। तस्मात् पूर्वं श्चुत्वसन्धेः नियमाः के? हर्ष महोदय, श्चुत्वसन्धेः नियमाः के? ओके, श्चुत्वसन्धेः सकार तवर्गस्य तवर्गाभ्यां तवर्ग शकार च वर्गाभ्यां योगे आदेशः
तत्तत् वर्गस्य no क्रमशः आदे तत् क्रमशः आदेशः भवति एक्साम्पल् उदाहरणार्थे तस्य स्थाने च तथ दधनस्थाने च ज ज ञ उत्तमम् तकारस्य स्थाने एवं वक्तुं सुलभमस्ति धन्यवादः सत्यं सकारः अथवा तवर्गीयव्यञ्जनानि पूर्ववर्णे अथवा परवर्णे भवितुमर्हति अपि च षकारः नो चेत् च वर्गस्य व्यञ्जनानि पूर्ववर्णे वा परवर्णे वा भवितुम् अर्हन्ति तेषां योगेन अत्र योगः इति अस्ति योगः इत्युक्ते पूर्ववर्णे एते वर्णाः भवितुमर्हन्ति परवर्णे एते वर्णाः भवितुम् अर्हन्ति इंटरचेंज कर्तुं शक्नुमः तेषां योगेन सकारस्य स्थाने षकारः अनन्तरं अन्यवर्णानां स्थाने चकार वर्गीयव्यञ्जनानि क्रमशः आगच्छन्ति कृपया एतत् स्मरन्तु किमित्युक्ते छत्वसन्धौ तस्य उपयोगम् आगच्छति अस्तु अखिला महोदय कृपया पठतु छत्वसन्धिः पदान्ते स्थितात् तद्वर्गीय प्रथमव्यञ्जनात् परस्य षकारस्य चकारो विकल्पेन आदेशो भवति यदि षकारात् परे स्वराः य र य ल व म न इत्येते वर्णाः भवन्ति एतत् पदं पुनः पठतु तत् this is dva तत्वर्गीय वा तत्तद्वर्गीय तत् वर्गीय पुनः पठतु सम्पूर्ण आम् महोदय पदान्ते स्थितात् तत्तद्वर्गीय प्रथमव्यञ्जनात् परस्य षकारस्य चकारो विकल्पेन आदेशो भवति ओके यदि षकारात् परे स्वराः य र ल व म न इत्येते वर्णाः भवन्ति किं वदति वाक्यं पूर्ववर्णः कः Okay, so Purva Varnaha is the Padante. If there are Ka, Cha, Ta, Ta, Pa. Varga, Vyanjana, Vargiya, Vanjana, the first alphabet. Yeah, the first Vyanjana. संस्कृते प्रयत्नं करोतु कृपया क वर्गस्य च वर्गस्य ट वर्गस्य त वर्गस्य प वर्गस्य प्रथमव्यञ्जनं पदान्ते अस्ति च उत्तमं पदान्ते सर्वेषां वर्गाभ्यां प्रथमव्यञ्जनम् अस्ति चेत् यथा क च ट त प तत्तु प्रथम पूर्ववर्णः भवति
अनन्तरं किं वदति वाक्यम्? अनन्तरं परवर्णः शकारस्य चकारो विकल्पेन आदेशः ओके परवर्णः शकार अस्ति चेत् विकल्पेन पूर्ववर्णपदान्ते चकारः आदेशः भवति इति वदति इति मन्ये। पूर्ववर्णस्य स्थाने चकारः आगच्छति वा किमपि अन्यस्य स्थाने आगच्छति वा? चकारस्य स्थाने चकारः भवति। प्रथमव्यञ्जनं क चट तप अनन्तरं यदि शकारः अस्ति चेत् शकारस्य चकारः इति भवति। परन्तु तत्तु विकल्पेन आगच्छति, नित्यं न विकल्पेन। परन्तु एकः अन्यः नियमः अपि अस्ति। किमस्ति? यदि शकारात् परे चकारस्य परे स्वराः अनन्तरं स्वराः अथवा य र ल व म न वर्णाः okay this also should be satisfied भवन्ति। अत्र नियमत्रयम् अस्ति। परवर्णः पूर्ववर्णः तु क चट तप अस्ति सम्यक्। तस्मात् अनन्तरं शकारः अस्ति, परन्तु शकारात् अनन्तरं किं भवेत्? स्वराः अथवा एते वर्णाः य र ल व म न अत्र पश्यन्तु, कोष्टके दर्शयामि। क चट तप इति पूर्ववर्णः अस्ति। तेषाम् अनन्तरं यदि शकारः अस्ति, तस्मात् अनन्तरं यदि परवर्णे स्वराः अथवा एते वर्णाः भवन्ति चेत् तदा एव शकारस्य चकारः इति विकल्पेन आदेशः भवति। वयम् एतावत् पर्यन्तं पूर्ववर्णः परवर्णः इति दृष्टवन्तः, परन्तु अत्र किमपि एकः मध्यवर्णः इति अस्ति। केवलं पूर्ववर्णः परवर्णः न, मध्यवर्णः अपि किमपि अस्ति। अथवा पूर्ववर्णे क चट तप, मध्यवर्णे शकारः, परवर्णे स्वराः, नो चेत् य र ल व म न सन्ति चेत् तदा एव विकल्पेन, सर्वदा न, नित्यं न, विकल्पेन शकारस्य चकारः भवति। अवगतम्? आं महोदय। प्रश्नाः सन्ति वा अत्र? सर्वे अवगच्छन्ति वा? उदाहरणं वदतु। What is Madhyavarnaha? This is the Paravarnaha Shakaram. Paravarna, for the Paravarna should be Swaraha. न अवगतं, पुनः पृच्छतु। The first part I understood, that Kachatatapa I understood. Kachatatapa should be the Purva Varnaha. Purva Padasya Padanta should be Kachatatapa. And Paravarnaha should begin with Sh. न, परवर्ण अत्र पश्यतु, परवर्णे किम् अस्ति इति. It's clearly labeled. Oh, then when does Shakaram come? The Madhyavarnaha. अहम् उदाहरणं दर्शयामि। एकक्षणं तिष्ठतु तत्र। अखिला महोदय पठतु।
उदाहरणं वाक् अधिकं शरः इति पूर्ववर्ण पदान्ते ककारः अस्ति अधिकं ककारः अस्ति अधिकं शकारः अस्ति तस्मात् अनन्तरं शकारः अस्ति शकारात् अनन्तरं रकारः अस्ति. It satisfies the condition एवं न पूर्ववर्णः कः? अवगतं महोदय. पूर्ववर्णः ककारः. तस्मात् अनन्तरं किम् अस्ति? Shakara. So wherever you see a varna with a halanta, it's easier to say that varna and karaha, add karaha. So kakaraha, shakaraha, instead of trying to struggle saying k, sh and all that. So it's easier to say shakara. So shakara only means this, not with at the end or a at the end, nothing like that. Shakara just means this varna with the halanta in the bottom. Same way kakara means this varna with the halanta at the bottom. So purvavarnaha kakaraha asti. Tasmat anantaram kim asti? Shakaraha asti. Tadanantaram kim asti? Tadanantaram swaraha asti. Akaraha asti athava swaraha asti. पूर्ववर्णः ककारः तस्मात् अनन्तरं शकारः तस्मात् अनन्तरं स्वरः तदा किं भवति? विकल्पेन शकारस्य स्थाने चकारः आदेशः आगच्छति. उत्तमम्. किं भवति अनन्तरं? वाक्चरः. सुधा महोदय, इदानीम् अवगतम्? महोदय, आं महोदय. These three have to be satisfied. Usually we have only seen Purvavarna and Paravarna, Parantu Atra Dvayoho Madhye Shakarah asti. So technically there is no thing called Madhyavarna. I think we are just adding it here and calling it Madhyavarna to understand it better. But if you look at your pustakas, there is no such thing as Madhyavarna. They only talk about Purvavarna and Paravarna. So here it is given for clarity only. Astu vikalpena vakcharaha iti bhavati no chet evameva tishtati. Evameva sandhim na यदि वयं कर्तुम् इच्छामश्चेत् वाक्शरः एव भवति. वाक्छरः अथवा वाक्शरः. अवगतम्? प्रश्नाः सन्देहाः सन्ति वा अत्र? वाक्छरः इत्युक्ते शरः इत्युक्ते Akila, let Akila Mahodaya try first. Arrow of words. Let Akila Mahodaya try first. Sharaha ityukte kim Akila Mahodaya? Sharaha. Banaha. Banaha ityukte janati kila? Mahodaya. Vak sharaha kim asti? Somebody's bana. Vak ityukte kim?
वागीश वागीश इत्युक्ते कः? गणेशः we had a discussion, परन्तु somebody who is a ईशा of वाक्, तत्र वाक् इत्युक्ते किम्? of speech. अतः वाक्शरः इत्युक्ते Very sharp words, is it? Somebody who can talk with sharp words, sharp replies. आम्, यत्र वाक् एव बाणः इव अस्ति, कटुत्वम् अस्ति। Piercing words. Piercing words. सत्यं। Piercing words. सत्यं सत्यं। वाक्ये कटुत्वम् अस्ति। अस्तु, वयं कानिचन उदाहरणानि पश्यामः, तदनन्तरं प्रायः सुलभतया अवगच्छन्ति सर्वे। सुधा महोदय, प्रयत्नं करोतु कृपया। तत् श्लोकेन तत् श्लो पूर्ववर्णः कः? पूर्ववर्णः तकारः। तकारः, परवर्णः शकारः, परवर्णः न, मध्यवर्णः इति वदामः। मध्यवर्णः शकारः, and then लकारः, परवर्णः लकारः। So it satisfies all the conditions. Then it becomes tat shlokena. Shlokena vikalpena. So tat shlokena also is correct. तत् श्लोकेन भवति अथवा किं भवति? यदि सन्धिं कर्तुं श्लोकेन। श्लोकेन वा? सत्यं। पूर्ववर्णः तकारः, परवर्णः लकारः, मध्ये शकारः। शकारस्य स्थाने छकारः आगच्छति, तत् श्लोकेन अथवा तत् श्लोकेन। अस्तु, रीटा महोदय। तत् शिवः, पूर्ववर्णे चकारः अस्ति, मध्यवर्णे षकारः अस्ति, तत्पश्चात् इवः अस्ति। इवः इत्युक्ते परवर्णः कः तत्र? इकारः। इकारः। स्वरः अस्ति। स्वरः अस्ति। सो शकारस्य स्थाने, मध्यवर्णे शकारस्य स्थाने छकारः आगच्छति, तत् शिवः विकल्पेन तत् शिवः एव तिष्ठति। सत्यं। तच्छिवः अथवा तच्छिवः। तच् इत्युक्ते किम्? टच् इति किमपि पदं नास्ति। प्रायः तस्मात् पूर्वं तत् इति पदमस्ति। तत् शिवः किमपि वाक्ये अस्ति, तकारस्य स्थाने चकारः श्चुत्वत्वेन आगच्छति। श्चुत्वसन्धेः नियमः कः? तकारः अस्ति चेत् तकारस्य स्थाने च वर्गाभ्यां क्रमात् आदेशः भवति। सो तकारः प्रथमः वर्णः अस्ति, अतः चकारः आगच्छति। तच् च्युत्वसन्धेः कारणात् तच् शिवः भवति। तच् शिवः
तच्छिवः इति भवति। छत्वसन्धेः नियमानुसारम्। नो चेत् तच्छिवः एव तिष्ठति। अत्रापि पश्यतु, तत् श्लोकेन श्चुत्वकारणात् तच्छ्लोकेन इति अपि भवितुम् अर्हति। नो चेत् तत् श्लोकेन इति छत्वकारणात् आगच्छति, नो चेत् तत् श्लोकेन इति एवमेव तिष्ठति सन्धिं विना। रुक्मिणी महोदय। चलच् अधिकं शुकः। चलच्छुकः पूर्ववर्णः वर्णः लकारः चकारः। Where is la coming from? चकारः मध्यवर्णः शकारः अन्तिमवर्णः सन्धेः अन्तिमवर्णः उकारः। सन्धेः अन्तिमवर्णः न, शकारस्य अनन्तरम् उकारः अथवा परवर्णः उकारः। तस्मात् कारणात् चलच्चित्रः विकल्पेन अथवा चलच्चित्रः अथवा शुत्वं भवति। चलत् शुकः चलच् शुकः। एकक्षणं। चलच्छुकः एवमेव तिष्ठति अथवा चलच्छुकः नो चेत् चलच्छुकः। चलच् इत्युक्ते किमपि पदं नास्ति, प्रायः तस्मात् पूर्वं चलत् इति किमपि पदमस्ति। चलत् अथवा चलत् शुकः इति च्युत्वसन्धेः कारणात् चलच् शुकः इति भवति। तत् चलच्छुकः वा चलच्छुकः वा भवति। अवगतम्? अवगतम्। The three ways of writing, are they all correct, or you just have to use these two? Chalachukah or Chalachshukah? यत्र अहं वदामि, यत्र यदि एवमेव अस्ति चेत् इट् डिपेण्ड्स्, विकल्पः अस्ति, अतः एवं भवितुमर्हति, नो चेत् एवं भवितुमर्हति। विकल्पः सन्धिः एतत्तु। So it's optional sandhi. So you'll see this or you'll see this. Yada kada evamapi drashtum shaknumah, because of the shchutva, and shchutva is nitya sandhi. You have to do the shchutva. Okay. Astu. Chalat shukaha ityukte. Shukaha, a parrot, kiraha. Charati, movie. Chalat कीदृशं पदं? कीदृशं, it's a pratipadikam. It's like a shatrantam. Shatrantam. Satyam. So अत्र एकः पैटर्न अस्ति। यत्र कुत्रापि पदान्ते यदि तकारः अस्ति चेत् सन्धौ चकारः चकारः भवति।
So tat Shivaha yatra astu. We'll see some more udaharanas. It will become more obvious. Ramu Mahodaya. विट् अधिकं शङ्करः पूर्वपदः टकारः वर्णः पूर्णवर्णः टकारः मध्यमवर्णः शकारः परवर्णः नो अकारः श प्लस अकारः विट्शङ्करः Vitshankara without doing the sandhi, but if you do sandhi, shakarasya sthane शकारः भवति atah therefore vit chankarah उत्तमं विट् शङ्करः अथवा विट् शङ्करः एवमेव तिष्ठति हर्ष महोदय तच् अधिकं शमश्रु सो पूर्व पदान्ते चकार अस्ति मध्ये शकार अस्ति तदनन्तरं मकार अस्ति एतत् पदं पुनः पठतु तच् श्मश्रु श्मश्रु शमश्रु न श्मश्रु श्मश्रु so it's निमित्तानि भवति चेत् तच् क्षमश्रु तच् क्षमश्रु किञ्चित् कष्टमस्ति वक्तुं तच्छमश्रु अथवा तच्छमश्रु अत्रापि छकारस्य पूर्वं न हाफ् अस्ति श्मश्रु I don't think this is written correctly. Tachmashru Mahodaya. It is written. Hold on. It is written correctly only. The font. It is half only. Because of the font, it looks like that. Parantu atra halantaha iti asti eva. Just like this shakara is only half, here the chakara is only half. Because of the font, it displays that way. Tach mashru athava tach mashru. Atrapi tach iti kimapi padam nasti. Tasmat purvam tat iti asti. Tat becomes tach because of chutva sandhi. Therefore, tat shmashru was the previous rupam that became tach shmashru, and because of chatva sandhi, it optionally becomes tach shmashru, or it can remain as it is and becomes tach shmashru. Shmashru ityukte? न जानाति अश्रु अत्र बियर्ड् अस्ति मधुमती महोदय उत्तमं मुस्टाश् अपि अस्ति वा मधुमती महोदय अस्तु कोशे उम्मुखे वर्धितलोम इति दीयते so on the face of a man the hair that is on the face अस्तु अहं केवलं बियर्ड् इति चिन्तितवान् मुस्टाश् अपि भवितुम् अर्हति अस्तु उत्तमम् अवगतं वा इस् दिस् क्लियर् प्रश्नाः सन्ति वा अत्र
अभ्यासं कुर्मः। अखिला महोदय, भवती करोतु। मधुलिट् हा, अधिकं शेते। हा, पदान्ते तकारः अस्ति। हा, अधिकं शकारः प्लस् ए. It satisfies all the त्रयः नियमाः. So it will become Madhulit Chete. Madhulit Chete Vikalpena. मधुलिट् क्षेते अथवा मधुलिट् क्षेते Madhulit एव। Chete. मधुलिट् क्षेते एव तिष्ठति, नो चेत् सन्धिं कुर्मश्चेत् मधुलिट् क्षेते। उत्तमम्। बाला महोदय। I don't see him anymore. चिन्ता नास्ति। राजश्री महोदय। नमस्ते महोदय। नमस्ते। तच् न प्रत्ययः पूर्वपदान्ते चकारः अस्ति, परपद पूर्वे शकारः, तत्पश्चात् नकारः अस्ति, अतः शकारस्य स्थाने चकारः भवति। तच् न प्रत्यय। उत्तमम्। तच्छ्ना प्रत्ययः, नो चेत् तच्छ्ना प्रत्ययः एव। श्ना इति किमपि प्रत्ययः अस्ति। अहमपि तत् किमस्ति अहं न जानामि, परन्तु श्ना इति किमपि प्रत्ययः अस्ति। सो तत् श्ना प्रत्ययः पूर्वं भवेत्। तत् becomes touch because of च्युत्वसन्धि। च्युत्वसन्धि। and विकल्पेन तत् तच्छ्ना प्रत्ययः भवति, नो चेत् एवमेव तिष्ठति। मधुमती महोदय। तत् प्लस श्लाघ्नं सो पूर्ववर्णस्य पदान्ते तकारः अस्ति, परवर्णस्य आदौ शकारः, आकारः अपि अस्ति। आकारः अस्ति वा? परवर्णः कः? लकारः अस्ति। लकारः अस्ति। छत्वं भूत्वा तत् श्लाघ्नम् अथवा तत् श्लाघनम् अथवा तत् श्लाघनम्। सत्यं। तत् श्लाघनम् अथवा तत् श्लाघनम्। अत्रापि छकारस्य अत्र हलन्त अस्ति। दिस् इस् नाट् द फुल् लेटर्। Because of the font, it shows as if it's a full varna, but there is a halanta here. But actually in that word, tat is actually transformed to touch. Only then it becomes touch slaghanam. उत्तमम्। प्रथमं तकारस्य स्थाने चकारः आगच्छति। किमर्थं चकारः आगच्छति? श्चुत्वसन्धि कारणात् तकारस्य चकारः भवति। तच् अनन्तरं शकारस्य छकारः भवति। तच् श्लाघनम् अथवा एवमेव तच् श्लाघनम् इति तिष्ठति। सो यत्र कुत्रापि अत्रापि पश्यतु, पदान्ते यदि तकारः अस्ति, so even though it is shown as touch, but it was tat only. So yatra kutrapi padante takarah no chet takarah asti chet sandhi anantaram chakarah chakarah dvayoho
द्वौ भवति। यत्र पदान्ते तकारः नास्ति चेत् एकमेव छकारः अस्ति। So that's an easy way to break the sandhi. यदि सन्धि विच्छेदं कर्तुं प्रयत्नं कुर्मः चेत्, so see here, there is only a chakara, there is no cha and cha. Here if you look, there is a small cha and a alpaprana chakara, mahaprana chakara. So wherever you see this combination cha and cha, 99.99% the purva pada ends in a takara. If you see only the chakara, then there is no takara at the end, it is something else. So that's an easy way to break this type of a sandhi. Because the takara changes to chakara due to shchutva. Avagatam? Avagatam Mahodaya. महोदय मम एकं सन्देहः अस्ति उदाहरणानि तत् प्लस answer is given as tat shlokena vikalpena, but in the last example which Madhumati Mahodaya said, it is converted into shtutvam and it is given as tach. So should we convert it into shtutvam or is it we can write as tat? Satyam, that's a good uttama prashnaha. So shchutvam nityam va vikalpam va? Shchutva sandhi, is that vikalpa or nityam? Nityam asti. Nityam asti chet karaniyam eva. So here it is given as tat shlokena just to illustrate this type of sandhi, the chatva sandhi. Parantu this is the correct form. Because we have to do the shchutvam, we have to write tach shlokena, no chet tat shlokena. Astu Mahodaya. The other form is given for illustration purpose only. Shlaghanam ityukte kim Madhumati Mahodaya? Shlaghanam is praise. Samskrite. Samskrite kim? Prashamsa. Prashamsa, stutihi. Shrutihi. Stuti. Abhinandanam. Abhinandanam. Uttamam. Bhanu Mahodaya, like there is, like I have one doubt here. Like cha, this is half, because in the like when we go to the last slide, like there it says that yes, at the top there should be a swara also, but we don't have swara here. The one which you have done. So cha, this is half or like here? Yes, in this one. Yeah, after the shla is not like this is it half. Doesn't. So it is either swara or yakara, lakara, repha, vakara, makara, nakara. So it can be either of those. Okay, dhanyavad. So atra shakarah asti, tasmat anantaram lakarah asti. Therefore the condition is satisfied. Now Lakshmi Mahodaya. Mahodaya. Mrich adikam shakatikam. Mrich sthane chakarastha sthane chakarah hi tishtati. Shakarasya sthane chakarah agachati. Mrich chakatikam. Shtutvam first bhavati. Mrit adikam shakatikam. Tat anantaram shtuttvasya karanat mrich shakatikam bhavati.
अन्ते किं भवति? मृच्छ इत्युक्ते मड्, शकटिकम् इत्युक्ते व्हील्, चक्रं तत् मृच्छ मृत् मृत् इट्स् मेड अप ऑफ मड. शकटिकम् इस् व्हील् वा? आम् महोदय. गाडी. Cart is it? Okay, sorry. न चिन्ता नास्ति, we are all learning. मृच्छकटिकम् अथवा मृच्छ शकटिकम् उत्तमम्. प्रथमं मृत् अस्ति, मृत् becomes मृच्छ because of chutvam, and that becomes mruchakatikam because of chatvam, or remains as mruchakatikam. The famous kavyam or something, no? Bhatta. Vayam सत्यं, मृच्छकटिकम् इति नाटकम् अस्ति, बहु प्रसिद्धं नाटकं. सत्यं. प्रशान्त महोदय. प्रशान्त महोदय न श्रूयते. आं महोदय करोतु. Vidvach Shraddha. So it would be then Vidvach. Okay, sure. Vidvach and then Vidvach Shraddha. Vidvach Shraddha अथवा विद्वत् श्रद्धा. सत्यम. So wherever you see chakara and chakara, what would be the padanta padam? Purva padante kim bhavati? Purva ta takara. Satyam. Vidvat shraddha. Satyam. Vidvat shraddha. Does she want to answer next? Sudha Mahoday. Tach adhikam shmashanam. Tach adhikam shmashanam. So it will be tachshmashanam. Tachshmashanam. नो चेत् एवमेव तिष्ठति. आम् महोदय. सो तच् इति किमपि पदं नास्ति, अतः तस्मात् पूर्वं किं भवेत्? तत् श्मशानं. श्मशानं. सत्यं. च्युत्वसन्धेः. These are quite tongue twisters, Mahodaya. सत्यं सत्यं. So again, तत् तस्मात् तत्र तकारः अस्ति अन्ते. तत् इत्यस्य पदे तकारः अस्ति. So takara, whenever we see a takara in the sandhi, we'll see both the alpa prana chakara and mahaprana chakara. So when we are doing the sandhi vichedam, whenever you see chakara and chakara, you can immediately assume that the purva pada ends in a takara. These are all tongue twisters. Satyam. Shmashanam ityukte? Graveyard. Samskrite? Shmashanam. Something Vigata Bhumi. Some Bhumi. Dahana Bhumi. Marubhumi. Marubhumi. Astu. Marubhumi na. Marubhumi na. Marubhumi is mirage. Marubhumi is mirage. So Preta Dahana Bhumi. Preta Dahana Bhumi. I thought Maru was. No. Maru is mirage va. Maru means sand. Astu. Mru is to die. No.
Mru is to. So that's why I thought Marubhumi means. Maru is desert. Okay. Many meanings. Desert, yeah. Bahuni bahava arthaha. Bahavaha Could it arthaha be santi. like Nirjala we say deshaha. Marusthal, the desert. Marusthal बोले तो क्या है हिंदी में? Desert. Desert. Oh, okay. My mistake then. Astu. Mahodaya, I think in Telugu it is Smashanam, Marubhumi. That's what I thought. No, Because the fourth chaturtha artha is to die. So because the mru dhatu means to die. To die. Yeah. So bahavaha arthaha santi. So Chaturtha arthaha graveyard asti va? Mahoday. It's Shimshan means where they burn Dah Karma Kurvanti. Tat sthala Shimshan iti kathyate. Smashana, that's not the point of discussion. Marubhumi is what we are trying to figure out. That is Registan. But I think in Telugu, that is like Sudhama they said, it can also mean Shmashana, as far as I remember. And if you look in Tamil also Smashanam means the cremation. Again, we are not talking about Smashanam, we are talking about Marubhumi. Maru. Astu. Sudha Anantaram. Rita Mahodaya, ekah prashna. So, when Sandhi Vicheda Samaye, Katam Likamaha Tat Shmasanam Athava Tat Shmasanam or no. For the Pariksha, you can write both, either of them. But normally you would write Tat. Oh, okay. For the Pariksha, we have to write. Rita Mahodaya. Dhavat Shashaha. Takaraha Shakaraha Dhavat Shashaha Vikalpena Dhavat Shashaha. Satya. Dhavat Shashaha no ched Dhavat Shashaha. Arthaha? Shashaha is Shashakaha. And Dhavat is running. Dhavat iti kidrusham padam? Shatranta padam. Uttama. Rukmini Mahodaya. Etach adhigam shvastanam. Etachshvastanam. Uttama. Etachshvastanam अथवा एतच्छ्वस्तनम् अत्र मया लिखितं श्वस्तनम् इत्युक्ते भविष्यद्वस्तु, so something that happens in the future. Shvastanam. Okay. Shva, tomorrow. Shva. Ramu Mahodaya. Rukmini Mahodaya, when it's not your turn, please mute yourself. Nashyat Shastram. Shakaraha. Shakaraha. Nashyat Shastram. Satyam. Nashyat Shastram. Nashyat Shastram. Uttamam. Nashyat Shastram. Ityukte kim? That Shastra which is destroyed. Getting destroyed. Getting destroyed. Nashyat Shatrantam. Anantaram Harsha Mahodaya. Idanim Sandhi Vichedam Karoti. Vishwarachasti. So Atra aham ekam clue dadami. Chakarasya purvam chakaraha nasti.
Chakaraha nasti. So this will not end in a takara. So is Viswarat Adhikam Cha Shasti. Satyam. So look at this one. If there is only one chakara, then most likely it will end, the Purvapada will end before whatever is the chakara, and simply replace the chakara with the shakara. Satya. Uttama. Virat Shasti. Shasti ityukte? Ruling. Rule. Niyamaha. Rules. Satya. Ruling. Vishwarat ityukte? Vishwa means Jagata. Satyam. Jagataha Maharajaha. Anantaram Akila Mahoday. Abhavat Chamashanam. Chana, half font. Abhavat Chamashanam. So if you see Chakara and Chakara. Yeah, so the Chakara should be actually Takara. So for the Vikchetanam, it will become Abhavat. And then simply replace the Chakara with the Chakara. With Shakara. Shmashanam. So therefore the answer is Abhavat plus Shmashanam. Uttamam. Abhavat Shmashanam. Rajashri Mahoday. Tasmat Shastram. Tasmat Shastram. Same pattern. Tasmat Shastram. Madhumati Mahoday. Tat Shatapat Tat Shtapatram. Atra Chakarah asti, Chakarah So asti. touch. Yeah, so it becomes touch. Then Shtapatram. So it doesn't become touch, it becomes tat. Right? So tat plus simply replace Chakara with Shakara. Chakara. Shtapatram. Tat Shatapatram. Tat. Is it Shatapatram or Stapatram? Because this becomes then Cha. It's not half Cha here then. It's a full Cha. Satyam. Shtapatram. Shtapatram. Shatapatram. Shatapatram. Shatapatram ityukte Mayuraha no chet Sarasaha. Anything that is born in a Saras. Atra Padmam iti vaktum shaknumaha. Because we are saying tat is Napumsaka and Kamalam is also a Napumsaka Padam. Atra so this is Padma Satyam. This is full. It is 100 letters, Mahodaya. No, this is full Chakara only. This font is giving issues. I'll search for a different font where it will clearly display whether it is half or full. Or it could mean 100 letters. Satya. 100 leaves. 100 leaves. 100 letters? 100 letters, leaves. Or 100 kamalas. It's called Sahasradala Patnam like that. Say that again. Sahasradala Patnam like that it is said, no? It is okay. Shatadala Patram. Shatadala Patram. Shatapatram. Oh, astu. Dhanyavadaha. Lakshmi Mahoday. Mahodaya. Etat Chatroho. Etat Chatroho.
ष्टुत्वम् अनन्तरम् एतच् अधिकं शत्रोः भवति. एतत् शत्रोः नो चेत् एतच् शत्रोः. सो परीक्षार्थम् एतच् शत्रोः, अवगमनार्थम् एतत् शत्रोः. प्रशांत महोदय. वाक्छनैः वाक्य शनैः. Why vakya? Where is the yakara coming from? No, like the first it was ka kha. No. Vak then. वाक् शनैः. उत्तमं. वाक् शनैः. सुधा महोदय. षट् शय्याः. षट् शय्याः. षट् शय्याः. एकमेव छकारः अस्ति. सो षट् शय्याः. रीटा महोदय. सम्राट श्रीनिवासः. सम्राट श्रीनिवासः. सत्यं. सम्राट श्रीनिवासः. रुक्मिणी महोदय. महत् शकटं महत् अधिकं शकटं. महत् शकटम्. उत्तमम्. अत्र एकः भगवद्गीतायां श्लोकः अस्ति. छत्वसन्धिम् उपयुज्यति. अत्र राजश्री महोदय कृपया पठतु. स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याद्धियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते. उत्तममस्ति. कृपया पुनः गायतु. स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याद्धियुद्धात् श्रेयोऽन्यत् क्षत्रियस्य न विद्यते. उत्तमं. कोऽपि जानाति वा श्लोकः किं वदति इति? हर्षा महोदय. तथा श्लोक वदति that स्वधर्म करणीयं. कः वदति एतत्? श्रीकृष्ण अर्जुनं वदति. श्रीकृष्णः अर्जुनं वदति. किं वदति? स्वधर्मं न त्यक्तव्यं. न विकम्पितुमर्हसि. Kampan should not be there. Like dharmyadhi. For the sake of dharma, dharmasya rakshanam karaniyam. Yuddha kuru. Yuddham kuru. Yuddham kuru. There is no paryaya pada for kshatriya. Anyat paryaya padam nasti. क्षत्रियस्य लक्षणमस्ति युद्धं करणीयम् अथवा त्वं युद्धं कुरु. उत्तमम्. उत्तमम्. राजश्री महोदय पदविच्छेदं करोतु. सन्धि कुत्र अस्ति वयम् अन्वेषयामः. स्वधर्मम् अपि च आवेक्ष्य अवेक्ष्य न विकम्पितुम् अर्हसि. धर्म्याद्धि एकमेव पदम् इति मन्ये. अत्र एकः नूतनसन्धिः अस्ति. धर्म्यात् हि
वयं परसवर्णसन्धिः दृष्टवन्तः। पूर्वसवर्णसन्धिः इति एकः अन्यः सन्धिः अस्ति। धर्म्यात् प्लस हि. So wherever there is a takara plus a hakara, then because of jashtvam, the ta becomes dakara, and then there is a dhakara that follows. We'll see it later. Parantu purva savarna sandhi, that is the sandhi here. That vichedam becomes dharmyat hi. धर्म्यात् हि Ah. युद्धात् श्रेयोः अन्यत् युद्धात् श्रेयः अन्यत् क्षत्रियस्य न विद्यते. उत्तमम्. So here युद्धात् श्रेयः इति छत्वसन्धिः अस्ति. युद्धात् श्रेयः अन्यत्. उत्तमम्. श्रेयः अन्यत् कीदृशः सन्धिः अत्र? विसर्ग उत्वं गुणं पूर्वरूपम्. उत्तमम्. अत्र च अवेक्ष सवर्णदीर्घसन्धि. अवेक्ष इत्युक्ते अवेक्ष्य वीक्षणम् अस्तु. वीक्षणम् इत्युक्ते अवलोकनम्. अवलोकनम्. अतः अवेक्ष कीदृशं पदम्? ल्यबन्तं पदम्. उत्तमम्. किमपि पश्चात् अनन्तरमपि अवेक्ष. आफ्टर् सीयिङ्ग् इट् आल्सो, आफ्टर् अवलोकनम् आल्सो. इदानीं विकम्पनम् इत्युक्ते कम्पनम्. अर्हसि. अर्हता नास्ति. तव अर्हता नास्ति. महोदय धातु न जानामि महोदय. मध्यमपुरुष एकवचनं. सत्यं. पश्यामः. अर्ह इति धातुः अस्ति. अस्तु. यथा भवत्या उक्तं लट्लकारे मध्यमपुरुष एकवचनम्. Arhasi, Arhasi comes in one more famous shloka in Bhagavad Gita. Na shochitum arhasi. What is the full shloka? Comes in many times. 4 or 5 times it comes. Oh, evam va. Astu. Natvam shochitum arhasi. Natvam shoshitum arhasi. Shochitum arhasi. Tasmat pariharyarthe natvam shoshitum arhasi. Pariharyarthe natvam shochitum arhasi. Satyam. So you are not eligible or something like that. Rukmini Mahodaya, prashnah kaha? विकम्पितुम् इति पदस्य अर्थः कम्पनं विना खलु? No, tumun pratyaya. Yeah, I know. Kampitum is tumun pratyaya, but to tremble. To tremble. I'm saying vikampitum means to tremble. You are not eligible to tremble. Ityartha. Dharmyat. Rajashri Mahodaya, Dharmyat. Kidrusham padam? Dharmyat. Dharmya iti ekam padam asti. Dharmya. Panchami. Panchami vibhakti. Dharmaha eva. Dharmya means dharma. From dharma. Yuddhat. From yuddha. Yuddhat. Ranat. Ranat. Uttamaha. उत्तमः इति स्वीकुर्मः. अन्यत् अन्यधर्मः क्षत्रियस्य
विद्यते विद्यते न भवति न तिष्ठति न भवति सो इदानीं वदतु श्लोकस्य अर्थः कः इति स्वधर्मस्य क्षत्रियः युद्धं करणं क्षत्रियस्य स्वधर्मः अतः तत् धर्मात् अर्जुनः न कर्तुं विकम्पनं कृत्वा युद्धं कर्तुं युद्धं न करणीयम् इति न चिन्तनीयम् अर्जुनः। उत्तमम् स्वधर्मः चिन्त्यते चेदपि त्वया न भेतव्यं भीतिः न प्राप्तव्यम् so your dharma as a kshatriya is to fight so looking at that dharma especially when you are doing a dharma yuddha to protect dharma you are not eligible to become fearful ityarthah samanyarthah avagatam महोदय अस्तु छत्वसन्धौ किमपि प्रश्नः अस्ति वा केऽपि प्रश्नाः सन्देहाः सन्ति वा so as I said dharmyat he is a purva savarna sandhi I have written it in the notes dharmyat ityukte dharmayuktah प्रश्नाः न सन्ति चेत् अग्रिम सुभाषितं पश्यामः रीटा महोदय भवती पठतु सत्यं तपो ज्ञानं हिंसतां च विद्वत्प्रणामं च सुशीलतां च एतानि यो धारयते स विद्वान् न तत्र शास्त्राध्ययनं हि कारणम् उत्तमं पुनः पठतु सत्यं तपो ज्ञानं हिंसतां च विद्वत्प्रणामं च सुशीलतां च एतानि यो धारयते स विद्वान् न तत्र शास्त्राध्ययनं हि कारणम् सत्यं तपो ज्ञानहिंसतां ज्ञानम् अहिंसतां च विद्वत्प्रणामं च सुशीलतां च एतानि यो धारयते स विद्वान् न तत्र शास्त्राध्ययनं हि कारणम् सुलभमेव किल सुलभम् अस्ति महोदय सत्यं तपो ज्ञानम् अहिंसताम् अत्र विद्वत्तः विदुषः के गुणानि सन्ति इति दीयते के गुणाः सन्ति इति दीयते सत्यं तपः ज्ञानम् अहिंसतां विद्वत् प्रणामं सुशीलताम् एतानि सर्वाणि यः धारयते सः एव विद्वान् अस्ति केवलं शास्त्रस्य अध्ययनं तस्य कारणं विद्वान् कोऽपि विद्वान् भवति इत्यस्य कारणं केवलं शास्त्राध्ययनं न एतानि सर्वाणि गुणानि एते सर्वे गुणाः यस्य सन्ति सः एव विद्वान् अस्ति अवगतम् झटिति सामान्यार्थं पठतु यः ऋतं तपस्यां विद्यां परपीडनस्य त्यागं सदाचारम् आचरति सः एव ज्ञानी भवति न तु केवलं ग्रन्थज्ञानं हि हेतुः सर्वेभ्यः अवगतं वा
एनिबडी प्रश्नाः सन्ति वा अत्र? वदतु रीटा महोदय किम्? अन्वयार्थं तत्पश्चात् पदविच्छेदनं पदविच्छेदं सन्धिकार्यं करोतु झटिति। सत्यं तपः तपः ज्ञानम् अहिंसतां तपः विसर्गसन्धि उत्तम गुणम् अस्ति ज्ञानम् अहिंसतां च अत्र अनुस्वारसन्धि अस्ति विद्वत् प्रणामं च अनुस्वारसन्धि अस्ति सुशीलतां च अनुस्वारसन्धि अस्ति एतानि यः धारयते विसर्गसन्धि उत्तम गुणम् उकारादेशः सः विद्वान् अत्र विसर्गस्य लोपः अस्ति न तत्र शास्त्राध्ययनं we may take a savarna dirgha sandhi अथवा एकमेव पदम् एकमेव पदम् अस्ति चेदपि पदस्य विभजनं पदस्य मध्ये सन्धिकार्यं नित्यं शास्त्र अध्ययनं हि कारणम् अत्र विद्वत् प्रणामम् इति एकमेव पदम् उत्तमम् पश्चात् व्याकरणांशाः सत्यं सत्य अकारान्त सत्य शब्दः नपुंसकलिङ्ग प्रथमा एकवचनम् एकक्षणं एते सर्वे विदुषः गुणानि सन्ति अतः प्रथमा विभक्ति वा द्वितीया महोदय क्षम्यतां चिन्ता नास्ति द्वितीया विभक्ति एकवचनं तपः तपस् शब्दः सकारान्त तपस् शब्दः द्वितीया विभक्ति एकवचनं ज्ञानं ज्ञान शब्द अकारान्त ज्ञान शब्दः द्वितीया एकवचनं नपुंसकलिङ्गे अस्ति अहिंसताम् अहिंसता आकारान्त स्त्रीलिंग द्वितीया एकवचने अस्ति एकक्षणम् अत्र सत्य इति पुल्लिङ्गपदमस्ति नपुंसकलिङ्गं न अहिंसता स्त्रीलिङ्गं सत्यं विद्वत् प्रणामं पुल्लिंग शब्दः अकारान्त पुल्लिंग शब्दः द्वितीया एकवचनं विद्वत् प्रणाम शब्दः it's not easy to know ahead of time if it's napumsakalinga or pullinga चिन्ता नास्ति सुशी च अव्ययम् अस्ति सुशीलता आकारान्त स्त्रीलिंग द्वितीया एकवचने अहिंसता and सुशीलता are स्त्रीलिंग पदास् द्वितीया एकवचनं एतानि एतद् शब्दः नपुंसकलिङ्गे एतानि प्रथमा बहुवचने अस्ति no एतानि what is it referring to? These qualities and these qualities are in Dvitiya Vibhakti, so it cannot be in Prathama Vibhakti. This is also Dvitiya Vibhakti. एतानि यः यत् शब्दः यः धारयते अत्र प्रथमा विभक्ति एकवचने अस्ति यत् शब्दः पुल्लिङ्गः धारयते दिस क्रियापदम् अस्ति धृ धातु धारयते ऋचे अस्ति महोदय धारयति निजन्तं धारयते प्रथमपुरुषः एकवचने आत्मनेपदी वा परस्मैपदी वा परस्मै नास्ति आत्मनेपदी अस्ति लकारः
लट्लकारः लट्लकार धृ धातु आत्मनेपदी लट्लकार प्रथम एकवचनं सः विद्वान् विद्वान् विद्वस् शब्दः सकारान्त पुल्लिङ्ग विद्वान् प्रथम एकवचने अस्ति विद्वान् सकारान्त विद्वस् शब्दः प्रथम एकवचनम् उत्तमम् तत्र शास्त्राध्ययनं शास्त्राध्ययनम् अध्ययनम् इस् नपुंसकलिङ्गे सो शास्त्राध्ययनं नपुंसकलिङ्गे अस्ति महोदय आम् सत्यं न शास्त्राध्ययनं कारणं द्वौ अपि नपुंसकलिङ्गे अस्ति सन्ति अकारान्त नपुंसकलिङ्ग प्रथम एकवचनम् अर्थ पर्यायपदानि पश्यामः सत्यं सत्यं न जानामि परन्तु ऐ सॉ इट् इट्स् ऋतं ऋतं तपः तपः तपस् अस्ति तपस्या तपस्यां सत्यं ज्ञानं ज्ञानं प्रज्ञाम् अथवा बुद्धिं सत्यं विद्याम् अहिंसताम् हिंसा विना विना हिंसा कृत्यम् सत्यं सम्यक् न जानामि आमां चिन्ता नास्ति परपीडनस्य त्यागं विद्वत् प्रणामं विद्वता कृते प्रणामं करोति विदुषः कृते गौरवं ज्ञानिनां पुरतः विनम्रताम् इति दीयते Does everybody understand विद्वत् प्रणामम् Mahodaya, can we say Vidwan Lok, doing pranama to Vidwan Lok, Vidwan? Satyam. That quality. Namaskara to. Satyam. The quality of doing namaskara to Vidwan is Vidvat Pranamam. Satyam. Meaning respecting somebody who's more, who has knowledge. Satyam. Sushilatam. Vinamratam. Sheelam. Vinamrata na Sheelam ityukte? Sheelam. Dhairyam? No. Angla Bhasha. Clean at heart, no Mahodaya. Satcharitram Mahodaya. Satcharitram. Uttamam. Satcharitram. Sadacharam. Clean at heart. Sheela. Sushila iti stri. Strilinge बालिकायाः नाम अपि अस्ति किल सुशीला एतानि धारयते धारणं करोति आचरणे स्थापयति सः विद्वान् ज्ञानी पंडितः प्राज्ञः यस्य प्रज्ञा अस्ति सः प्राज्ञः शास्त्राध्ययनं ग्रन्थाध्ययनं कारणं हेतुः so tatra also asmin sandarbhe vidvatve so tatra means in this context so in the context of the shloka tatra means in this context or
one who has all these qualities. When we are talking about who is a Vidwan versus who is not, so Tatra means that's what it means in this particular instance, Vidvatve. अस्तु झटिति अन्वयं करोतु प्रश्नान् पृच्छतु धारयते क्रियापदम् अस्ति कः धारयति धारयते कः धारयति यः धारयते कानि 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 धारयति धारयते एतानि धारयते एतानि धारयते कीदृशानि एतानि देन् सत्यं तपः ज्ञानम् अहिंसतां विद्वत्प्रणामं सुशीलताम् एतानि च उत्तमम् सः विद्वान् अस्ति मे ऐ टेक् अस्ति यत्र अस्ति अथवा भवति सः कः सः विद्वान् सः कः सः विद्वान् then you have to do the other one as a separate न तत्र शास्त्रादि कारणं भवति भवति अध्याहृतं किं भवति कारणं सत्यं कारणं कारणं न भवति न भवति किं न भवति कारणं न भवति कारणं न भवति कीदृशं कारणं न भवति शास्त्राध्ययनं कारणं न भवति कुत्र कुत्र तत्र कुत्र तत्र satyam so that is very nice. So what you have done, that is one way of doing it. There is another way also of doing it, where the kriya padam is not taken directly. They are taking bhavati as the kriya padam, and then they are saying kaha bhavati vidwan bhavati kaha vidwan bhavati yah dharayate किं किं धारयते एतानि सर्वाणि धारयते यथा भवत्या उक्तम् एतत् सर्वम् अनन्तरं न भवति किं न भवति कारणं न भवति किं कारणं न भवति शास्त्राध्ययनम् अन्तिमे कः न भवति सः विद्वान् न भवति कः विद्वान् न भवति यः. So this is another way of doing it. I think I like your way of doing it. Dharayate, यः then सः यः and प्रथमः यः then अन्तिमे सः यः सः. Correct. So I like your way of doing it, where you have taken dharayate as the kriya. But this is another way of doing it. So whenever we encounter yaha and saha, where we are combining two different vakyas, it's a little tricky to ask the prashna. So there are different ways of doing the anvaya. So this is one way of doing it. Gruham gatva ekavaram adhyanam karotu anantaram prashnaha santi chet agrima kakshayam pruchhatu. Bhanu Mahoday, I have like one question, like do we have to always follow this, like for example in the second one, like kim na bhavti karanam, kim karanam na bhavti, but I did one that I couldn't like link like that, but I made different questions in one of the homework. As long as you are able to use all the padas and link yaha and saha correctly, yad and tad correctly, you can ask in multiple ways.
there is no one standard way. So here also Rita Mahodaya took dharayate as the kriya padam and did it. This is showing a different way, so you can do it another way also. Okay. Dhanyavad. Okay, Anvaya, one quick question. Is it is it jnanam or jnanam, Mahodaya? Nya, right? Jnanam. Cha cha ja ja nya. Anvayam vadatu Mahoday. यः सत्यं तपः ज्ञानम् अहिंसातां विद्वत्प्रणामं सुशीलतां च एतानि धारयते सः विद्वान् विद्वान् तत्र शास्त्राध्ययनं न हि कारणम्. उत्तमम्. सः विद्वान् अस्ति यः सत्यम् एतानि च धारयते. Just like you said, but the order is reversed. तत्र शास्त्राध्ययनं हि कारणं न अस्ति. तात्पर्यं गृहं गत्वा पश्यन्तु. अवगतम्? अत्र प्रश्नाः सन्ति वा, सन्देहाः सन्ति वा? Astu, please take a look at the Anvaya carefully, and if you have sandehas, ask in Signal or send an email. Rukmini Mahode, Mangala Shlokam Karotu, Samapayamaha. पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै श्रीनारायणाय इति समर्पयामि. ॐ हरिः ओं श्रीगुरुभ्यो नमः. हरिः ओं. धन्यवादः महोदय. सर्वेषां कृते धन्यवादाः. धन्यवादः.